ज्ञानं मोस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिव्यान्धा प्राणिनः केचिद्दात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयो ज्ञानिनो मनुजा सत्त्वं किन्तु ते न हि केवलम् यतो हि ज्ञानिनो सर्वे पशुपक्षी मृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्नत तथोभयो ज्ञानयोऽपि सति पश्यैतान् पतगञ्छावचञ्चिषु कणः मोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुष मनुजव्याघ्र सायभिलाषासुतान् प्रति लोभात् प्रत्युपकाराय नन्येते किं न पश्यसि तथापि ममता वर्ते मोहो गर्ते निपातिता महामाया प्रभावेन संसार स्थितिकारिणा तन्नात्र विषयः कार्यो योगनिद्रा जगत्पते महामाया हरेश्चैत्व तया संमहते जगत् ज्ञानिनामोऽपि चेतांसि देवी भगवती हि सा बलाद् कृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं यगहदेत्व चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये दृष्टादोषयोऽपि विषये ममत्ताकृष्टमानसौ तत्केनैतन महाभाग जनमोह ज्ञानिनारपि ममास्ता च भवतेस्ता विवेकान्धस्तमूढता। ऋषिरुवाच ज्ञानं मोस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिव्यान्धा प्राणिनः केचिद्दात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयो ज्ञानिनो मनुजा सत्त्वं किन्तु ते न हि केवलम् यतो हि ज्ञानिनो सर्वे पशुपक्षी मृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्नत तथोभयो ज्ञानयोऽपि सति पश्यैतान् पतगञ्छावचञ्चिषु कणः मोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुष मनुजव्याघ्र सायभिलाषासुतान् प्रति लोभात् प्रत्युपकाराय नन्येते किं न पश्यसि तथापि ममता वर्ते मोहो गर्ते निपातिता महामाया प्रभावेन संसार स्थितिकारिणा तन्नात्र विषयः कार्यो योगनिद्रा जगत्पते महामाया हरेश्चैत्व तया संमहते जगत् ज्ञानिनामोऽपि चेतांसि देवी भगवती हि सा बलाद् कृष्य मोहाय महामाया प्रयच्छ तया विसृज्यते विश्वं जगदेत चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसार स्थितिकारिणा सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार सरात्मिका सुधा तमक्षरे नित्ये। त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यायनुचार्या विशेषतः तमेव सावित्री सा त्वं देवी जननी परा त्वयैव धार्यते सर्वं त्वयि त्वत् सृज्यते जगत् त्वयि त्वत् पाल्यते देवी तवत्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतयोष्व जगन्मये महाविद्या महामाया महामेधा महाश्रुति महामोह च भवति महादेवी महाश्री प्रकृतिस्त्वं हि सर्वस्व भूलत्रय विभाविनी कालरात्रि महारात्रि महोरात्रिश्च दास्या त्वं श्रीं त्वं ह्रीं त्वं ईश्वरी त्वं बुद्धि बद्धलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरा भोगिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भूषण्डी परिघायुधा शम्भ शम्भतरः शेष शम्भस्त्वाति सुन्दरी परा परारं परमा तमेव परमेश्वरी। जय जय जय। नमः देव्यै महादेव्यै शिवावैत सततं नमः। नमः प्रकृत्यै भद्रावै नियता प्रणताः स्मतां रौद्रावै नमः नित्यावै गौर्जै धात्रै नमो नमः। ज्योत्स्नावै चैन्द्रूपिण्यै सुखावैत सततं नमः। कल्याण्यै प्रणतावृद्धै सिद्धै कूर्मो नमो नमः। नैऋत्वै भूभृतां लक्ष्मै सर्वान्नैते नमो नमः। दुर्गा वै दुर्गपारा वै सारा वै सर्वकारिण्यै ख्यात्वै तथैव कृष्णा वै धूम्रा वै ते सततं नमः। अतिः सौम्य अतिः रौद्रा वै नतास्तस्यै नमो नमः। नमो जगत प्रतिष्ठा वै देव्यै कृत्वै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्येत्तपविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी। सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रीतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। দশ হাতে মার দশটি অস্ত্র, সন্তান তরে সদা সশস্ত্র। দশ হাতে মার দশটি অস্ত্র, সন্তান তরে সদা সশস্ত্র। হৃদয় মাঝার কাম ক্রোধ রূপী অসুরে করে নিধন। হৃদয় মাঝার কাম ক্রোধ রূপী অসুরে করে নিধন। দুর্গা সবার দুর্গতি নাশে, দুর্গা সবার আপন জন। দুর্গা আমার, দুর্গা তোমার, দুর্গা সবার আপনজন। দুর্গা আমার, দুর্গা তোমার, দুর্গা সবার আপন জন। দুর্গা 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 বল রে মন, দুর্গা বল রে মন। দুর্গা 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 বল রে মন, দুর্গা বল রে মন, দুর্গা বল রে মন। দুর্গা সবার দুর্গতি নাশে, দুর্গা সবার আপন জন। দুর্গা আমার, দুর্গা তোমার, দুর্গা সবার আপনজন। দুর্গা আমার, দুর্গা তোমার, দুর্গা সবার আপন জন। শ্রীখোল বাদক বর্ধমান জেলার কেতুগ্রাম থানার খেয়াইবান্দা গ্রামের শ্রী পরমানন্দ ঘোষ। বালার বিদ্যুতিমিন্দু কিরীটাম তুঙ্গকূচাং নয়নত্রয়যুক্তাম স্মেরমুখীং বরদাং কুশপাশা ভীতিः करां প্রভজে ভুবনেশিন। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच। देव्या हते तत्र महासुरेन्द्रे शैन्द्राः शूरा वह्निपूरगमस्तां कात्तायणीं तुष्टपुरीष्टलभाद् विकासि वक्त्रास्तु विकासितासा। देवी प्रपन्यार्ति हरे प्रसीद प्रसीद मातः जगतोऽखिलस्व प्रसीद विश्वेश्वरी पाहि विश्वं त्वम् ईश्वरी देवी चराचरस्व। ॐ आधारभूता जगतः स्तमेका महीश्वरूपेण यतः स्थितासि अपां स्वरूप स्थितया तहि त्वत् यापाज्यते कृत्स्नमलङ्घ बीर्जे त्वं वैष्णवी शक्तिरनन्त बीर्जा विश्वस्य बीजं परमासि माया सन्मोहितं देवि समस्तमेत्वत् त्वं वै प्रसन्ना भुवि मुक्तिर्हेतु विद्या समस्त्वास्तव देवि भेदा स्त्रिय समस्त्वाः सकलाः जगत्सु तैकयाः जगत् पूरितमम्ब पैत्वत् काते स्तुति। स्तव्या परापरोक्ति सर्वभूता यदा देवी सर्गमुक्ति प्रदायिनी त्वं स्तुताः स्तुत एका वा भवन्तु परमोक्तय सर्वस्य बुद्धिरूपेण जनस्व हृदि संस्थिते सर्गापवर्गदे देवी नारायणि नमस्तुते। ॐ कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्य परतौ शक्ते नारायणि नमस्तुते। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणि नमस्तुते। सृष्टि स्थिति विनाशानां शक्तिभूते सनातनि गुणाश्रये गुणोमये नारायणि नमस्तुते। शरणागत दीनार्थ परित्राण परायणे सर्वस्वार्ति हरे देवी नारायणि नमस्तुते। हंसयुक्त विमानस्ते ब्रह्माणि रूपधारिणि कौशम्भस्खरिके देवी नारायणि नमस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमस्तुते। मयूर कुक्कुटवृते महाशक्तिधरो नघे कौमारी रूप संस्थाने नारायणि नमस्तुते। ॐ शङ्ख चक्र गदा सार्ङ्ग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमस्तुते। गृहीत प्रसीद वैष्णवी रूपे नारायणि नमस्तुते। गृहीतग्रमहाचक्रे दंष्ट्वधृत वसुन्धरे वराहरूपिणी शिवे नारायणि नमस्तुते। नृसिंहरूपेणग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राण सहिते नारायणि नमस्तुते। ॐ किरीटिनि महावज्रे सहस्र नयनोज्ज्वले वृत्तः प्राणहरे चैन्द्रि नारायणि नमस्तुते। शिवदूति स्वरूपेण हतः दैत्य महाबले घोररूपे महारावे नारायणि नमस्तुते। दंष्ट्रा कराल वदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमस्तुते। लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि सधे ध्रुवे महारात्रि महाविद्ये नारायणि नमस्तुते। मेधे सरस्वती वरे भूतिबाभ्रवी त्वामसि नियते त्वं प्रसीदेशे नारायणि नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्य स्त्राहिनो देवी दुर्गे देवी नमस्तुते। एतत् ते वदनं सौम्यं लोचनत्रय भूषितं पातु नः सर्वभूतेभ्य कात्यायनि नमस्तुते। ज्वालाः करालमतुग्रम् अशेषाहसुरसूदनं त्रिशूलं पातु नः भूते भद्रकाली नमस्तुते। ॐ हीनस्ति दैत्य तेजांसि स्वनेनापूर्जजा जगत् सा घण्टा पतु नो देवी पापेभ्यः सुतानिव। ॐ असुरा शृगवसा पङ्कचोचितस्तकरोज्ज्वलः शुभाय खर्गो भवतु चण्डिके त्वां नता वयम्। रोगान् अशेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान्नभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रयतां प्रयान्ति। ॐ एत्वं कृतं यत् कदनं त्वयाद्य धर्मद्दिशां देवी महासुराणां रूपैरनेकैः बहुधात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकः द्वीपेद्यासु वाक्येषु च का तदन्या ममत्तगरते अति महान्धकारे बिभ्रामयो त्वद् तदतीव विश्वम्। रक्षांसि यत्राग्रविशाश्च नागा। यत्र हारयो दस्युबलानि यत्र दवानलो यत्र तथावधि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपालयत विश्वं विश्वात्मिका त्वं धारयीसीति विश्वं विश्वेश्वबन्दा भवति भवन्ति विश्वाश्रयाजे त्वयि भक्ति नम्रा देवी प्रसीद परिपालय न हरिभीत नित्यं यथा शूरवधादुनैव सद्य पापानि सर्वजगतां च समग्नयासु उत्पात पाकजनितांश्च महोपसर्गान् प्रणत्वानां प्रसीदत्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामिज्ये लोकानां वरदा भव लोकानां वरदा भव लोकानां वरदा भव। मा सर्वमङ्गलमयि मङ्गल करो मा सर्वमङ्गलमयि मङ्गल करो मा सर्वमङ्गलमयि मङ्गल करो। जय जय कराली जय जय कराली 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 जय तारा जय तारा जय तारा तारिणी तारिणी तारिणी। ॐ शान्ति ॐ शान्ति।